सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। नमः सभाय नमः नमः सभाभ्यः सभापतिभ्यश्च। अद्य गीता जयंती महोत्सवे मिलिताः वयं सर्वे अयि मान्याः संस्कृतोपासकाः प्राध्यापकाः प्राचार्याः प्रियविद्यार्थिनश्च संस्कृतानुरागिणः गीतोपासकाः मम भ्रातरः भगिन्यश्च। अद्य गीता जयंती विद्यते। गीता सुगीता कर्तव्या इमन्यैः शास्त्रविस्तरैः यः स्वयं पद्मनाभस्य मुखपद्मात् विनिसृतः। अर्थात श्रीमद्भगवद्गीता भगवतः श्रीकृष्णस्य मुखात् निर्गता अस्ति। श्रीमद्भगवद्गीतायाः प्रत्येकम् अक्षरं ब्रह्मतुल्यमस्ति। अतएव श्रीमद्भगवद्गीतायाः मूल्यम् अमूल्यं विद्यते। यथा मानवजीवनम् अमूल्यमस्ति तथैव इयं श्रीमद्भगवद्गीतायाः प्रत्येक अक्षरम् अमूल्यमस्ति। अद्य मम विषयः मानवजीवनस्य सर्वसमस्यायाः समाधानं श्रीमद्भगवद्गीतायां विद्यते इति विषयोपरि किञ्चित् वक्तुं कामोऽस्मि। सावधानतया शृण्वन्तु भवन्तः। मानवजीवनम् अतीव अमूल्यम् अस्ति। गीता अपि अमूल्या अस्ति। अतएव जीवनस्य विज्ञानं किमस्ति तर्हि जीवनस्य विज्ञानं श्रीमद्भगवद्गीतायां सर्वं प्रतिपादितमस्ति। मानवेन कथं जीवनं जीवितव्यं, कथं व्यवहारः कर्तव्यः, एवं कथं स्वजीवनयापनं कर्तव्यम्, एवं स्वकीयजीवने समस्यायाः प्रादुर्भावो भवेत् तदा तस्याः समस्यायाः समाधानं कुत्र अस्ति तर्हि कुत्रापि न गन्तव्यम् अन्वेषणार्थं श्रीमद्भगवद्गीतायाम् एव मानवजीवनस्य सर्वाः समस्यायाः समाधानं प्रदत्तम् अस्ति। अस्माभिः ज्ञायते अद्य जीवनं बहु कष्टकरं मानवानां विद्यते। आबाल्यादेव कष्टकरं जीवनं सर्वे मानवाः जीवन्ति। यथा उक्तमस्ति प्रथमेनार्जिता विद्या अर्थात छात्रजीवनं। छात्रजीवनमपि बहु कष्टकरमस्ति। कारणं स्पर्धायाः युगो वर्तते। सर्वत्रैव परीक्षा वर्तते। परीक्षायाम् अंकानाम् उपरि एव अधुना सर्वं प्रचलति। एवं शिक्षणमपि
बहु महर्घं जातमस्ति। एतदर्थं छात्राः शिक्षणग्रहणे अवश्यमेव मानसिकपरितापयुक्ताः ते भवन्ति। अत एव कदाचित् कुत्रचित् अस्माभिः विलोक्यते, छात्राः समीचीनरीत्या अंकाः न लब्धाः छात्रैः, एतदर्थं ते आत्महत्यां कुर्वन्ति। अत एव गीतायाम् उक्तमस्ति यत् छात्रैः भवतु नाम कष्टकरं शिक्षणमस्ति, स्पर्धायाः युगो वर्तते, यत्किमपि बुद्ध्यानुसारम् अस्माभिः लिखितं पठितं तदा निराशा न धारणीया, मानसिकपरितापः न ग्रहणीयः। अत एव उक्तमस्ति भगवता श्रीकृष्णेन, यथा विषादः आगच्छति चेत् अर्जुनः अपि विषादयुक्तो जातः, तदा भगवता श्रीकृष्णेन उक्तमस्ति यत् क्लैब्यं मास्मगमः पार्थ नैतत् उपपद्यते। अर्थात क्लैब्यं मास्मगमः पार्थ, हे पार्थ, मानसिकपरित्यागस्य अधुना परित्यागं कृत्वा, नपुंसकतायाः परित्यागं कृत्वा युद्धाय कृतनिश्चय सज्जो भव, युद्धं त्वया करणीयमेव, निश्चयं कुरु, अहं युद्धं करिष्यामि। अतएव प्रथमा या समस्या छात्रजीवने मानसिकपरितापः, डिप्रेशन्, विषादः, तदर्थम् उक्तमस्ति क्लैब्यं मास्मगमः पार्थ युद्धाय कृतनिश्चय। नपुंसकतायाः त्यागं कृत्वा हे अर्जुन त्वं संघर्षं कुरु, युद्धं कुरु, निश्चयं कुरु, युद्धस्य निश्चयं कुरु। अतएव छात्रैः अपि अवधारणीयं भगवता श्रीकृष्णस्य वाक्यं स्वजीवने सन्धारणीयं यत् युद्धाय कृतनिश्चयः, आत्महत्या न कर्तव्या, संघर्षः करणीयः, मानसिकपरितापस्य परित्यागो विधेयः, एवं नैराश्यं, डिप्रेशन्, प्रेशर् इत्यादिकं सर्वं त्यक्त्वा युद्धाय कृतनिश्चयः। जीवने संघर्षः कर्तव्यः, जीवनं युद्धमस्ति इति मत्वा निश्चयेन अग्रे पठनीयं, गन्तव्यं, यत्किमपि कार्यं कर्तव्यं, किन्तु कदापि मानसिकपरित्यागं गृहीत्वा आत्महत्या न कर्तव्या। डिप्रेशन् एवं प्रेशर् इत्यादिकं सर्वं त्यक्त्वा युद्धाय कृतनिश्चयः, निश्चयेन संघर्षो विधेयः। अधुना द्वितीया समस्या अधुना अस्माभिः विलोक्यते। वित्तेनार्जितं धनम्, अर्थात् सेवा अपि कर्तव्या, कार्यमपि कर्तव्यं। गीतायाम् उक्तमस्ति कर्मण्येवाधिकारस्ते मा फलेषु कदाचन, कर्म तु करणीयमेव, कर्म विना गतिर्नास्ति। धनस्य आवश्यकता भविष्यत्येव। अतएव धनार्जनार्थं कर्म कर्तव्यं, सेवा कर्तव्या, नौकरी कर्तव्या। नौकरी मध्येपि
ये उच्च अधिकारिणः अस्माकम् अस्ति ते वाक्ताडनमपि कुर्वन्ति। अत एव वाक्ताडनादिकं सर्वं सोढ्वा स्वकीयकार्यं कर्तव्यम्। स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवाः। मानवाः कदा सफलतां प्राप्नुवन्ति तर्हि स्वकर्म समीचीनरीत्या मानवाः करिष्यन्ति चेत् तदा एव सिद्धिं ते मानवाः विन्दन्ति अर्थात् प्राप्नुवन्ति। सिद्धिं प्राप्नुवन्ति अर्थात् सफलतां प्राप्नुवन्ति। स्वजीवनार्थं धनार्जनं ते कर्तुं समर्थाः भविष्यन्ति। अत एव उक्तमस्ति कर्म कुरु कौन्तेय, हे कौन्तेय त्वं कर्म कुरु अर्थात् कार्यं कर्तव्यं। किन्तु उच्च अधिकारिणः यदा परितापः मानसिकपरितापः दीयते चेत् तदा सोढ्वापि कार्यं कर्तव्यं, कर्म कर्तव्यं। यथा उक्तमस्ति सिद्धिं विन्दन्ति मानवाः। अत एव अवश्यमेव कार्यं करणीयं। कार्यकरणे कदापि किमपि लेशमात्रमपि संकोचः न कर्तव्यः इति गीतायाम् उक्तमस्ति। एवम् अस्माभिः अधुना विलोक्यते कृषकाः कृषिं कुर्वन्ति, किन्तु अतिवृष्टि अनावृष्टि इत्यादि कारणेन यत्किमपि धान्यं क्षेत्रे अस्ति तत्सर्वं नष्टं भवति। अत एव ते बहु मानसिकरूपेण पीडिताः कृषकाः भवन्ति। ते आत्महत्यां कुर्वन्ति। कारणं तेपि नैराश्यं धारयन्ति। अधुना किं भविष्यन्ति, सर्वं मम नष्टं जातमस्ति। एवम् अधुनैव अस्माभिः विलोकितं श्रुतमस्ति यत् निर्वाचनस्य कार्यं प्रचलति। निर्वाचनस्य कार्यं प्रचलति, तत्र कार्यभारः ये शिक्षकाः सन्ति तेषाम् उपरि बहु वर्तन्ते। एवम् अन्ये ये कर्मकराः सन्ति सर्वकारस्य तेषाम् उपरि अपि बहु मानसिकपरितापो विद्यते। बहु कार्यकरणेन तेपि मानसिकपरितापं धारयन्ति एवं ते आत्महत्यां कुर्वन्ति। अत एव गीतायाम् उक्तमस्ति कदापि मानसिकरूपेण मानसिकनैरास्यं मानसिक हताशा एवं मानसिक नैरास्यं न धारणीयम्। किमर्थमिति चेत् उक्तमस्ति यत् अवश्यमेव भगवतः चिन्तनं कर्तव्यं, कर्म कर्तव्यं। मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु। मनः भगवत् श्रीकृष्णस्य चरणकमले एव मनः स्थापितं चेत् भवतु नाम दुर्भिक्षमागतं, भवतु नाम बहुकार्यभारः समागतः, किन्तु तथापि यदा मनः चञ्चलं न भवेत् चेत् तदा एव विजयप्राप्तिर्भविष्यति।
जीवनरक्षा भविष्यति, जीवनस्य नाशो न भविष्यति। कारणं गीतायाम् उक्तमस्ति, वासांसि जीर्णानि यथा विहाय आत्मनः मृत्युर्न भवति, शरीरस्य मृत्युर्भवति। यदि गीता पठिता चेत् कृषकाः अपि ते ज्ञानं करिष्यन्ति यत् आत्मनः नाशो न भविष्यति, किन्तु शरीरस्य नाशो भविष्यति। एवं उक्तमस्ति, कुरु मदार्पणं, यदागतं किमपि हान्यादिकं तत्सर्वं भगवत इच्छा, हरि इच्छा बलीयसी इति मत्वा यदि कार्यं क्रियते कृषकाः चेत् वा कर्मचारिणः चेत् तदा तेषां जीवनं नष्टं न भविष्यति। सुचारुरूपेण ते कार्यं कर्तुं समर्थाः भविष्यन्ति। अनेन प्रकारेण गीतायां ये कर्मकराः सन्ति, ये कृषकाः सन्ति, ये अन्ये गृहे ये व्यापारं कुर्वन्ति, वैश्याः सन्ति, व्यापारिणः सन्ति, ते व्यापारं कुर्वन्ति, तदा तु व्यापारे कदाचित् कदाचित् बहु हानिर्भवति। अत एव मानसिकपरितापो भवति। अहो, कोटिपरिमितं धनं मम तु बुरुडितम्, अधुना किं भविष्यति? अत एव मानसिकपरितापेन आत्महत्यां ते व्यापारिणः कुर्वन्ति। यदा ते गीता अध्ययनं करिष्यन्ति चेत्, गीतायाः सिद्धान्तमस्ति तद् धारयिष्यन्ति चेत्, तदा तेपि आत्महत्यां नैव करिष्यन्ति, स्वकीयजीवनस्य रक्षा भविष्यति। कुरु मदार्पणं, हानिर्जाता सुखदुःखसमे कृत्वा लाभालाभो जयाजयो स्थितप्रज्ञस्य या भाषा। स्थितप्रज्ञो यदा भविष्यति चेत्, गीतायां स्थितप्रज्ञस्य लक्षणं प्रतिपादितमस्ति। सुखदुःखसमे कृत्वा लाभालाभो जयाजयो। सुखमागमिष्यति चेत्, दुःखमागमिष्यति चेत्, लाभो भविष्यति चेत्, जयो भविष्यति चेत्, हानिर्भविष्यति चेत्, सर्वं भगवता एव प्रदत्तम् अस्ति इति मत्वा कार्यं क्रियते चेत्, तदा जीवनरक्षा भविष्यति। कृषकाः आत्महत्यां नैव करिष्यन्ति। कर्मकराः ये सन्ति, निर्वाचनस्य कार्यं कुर्वन्ति, तेपि स्वस्थ मनसा कार्यं करिष्यन्ति। एवं व्यापारिणः, गृहिण्यः, एवं सर्वेपि ये व्यापारं कुर्वन्ति ते जनाः सर्वेपि भवतु भगवदिच्छा इति स्थितप्रज्ञस्य लक्षणं यदि धृत्वा कार्यं क्रियते चेत् किमपि आत्महत्यादिकं ते न करिष्यन्ति। तेषां जीवनस्य रक्षा अवश्यमेव भविष्यति। अधुना तृतीया जीवने समस्या अस्ति यत् पारिवारिकदुःखं क्लेशादिकं बहु वर्तते। तर्हि पारिवारिकदुःखं क्लेशादिकम् अस्ति चेत् तदा किं कर्तव्यं? तस्मिन् विषये गीतायाम् उक्तमस्ति यत् पारिवारिकदुःखमस्ति चेत् तदा तु स्थितधीर् मानवाः भवन्तु। कुत्रचित्
पुत्रस्य क्लेशो वर्तते, कुत्रचित् पुत्र्याः क्लेशो वर्तते, कुत्रचित् धनागमो न भवति गृहे, कुत्रचित् रोगादीनां बहु तत्र कष्टमस्ति। तादृशं पारिवारिकक्लेशादिकं दुःखादिकम् आगमिष्यति चेत् तदा मानवैः किं कर्तव्यम् इति समस्यायाः समाधानं प्रदत्तमस्ति श्रीमद्भगवद्गीतायाम्। उक्तमस्ति दुःखेषु उद्विग्नमनाः सुखेषु विगतस्पृहाः वीतरागभयक्रोधः स्थितधिर्मुनिरुच्यते। मुनिवत् कार्यं कर्तव्यं, स्थिरबुद्धिर्युक्तैर्भाव्यं, तदा तु पारिवारिकदुःखानां क्लेशानां शान्तिर्स्वयमेव भविष्यति, समययापनं भविष्यति। शनैः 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 समयस्य परिवर्तनमपि भविष्यति। अधुना दुःखमस्ति, किञ्चित् कालानन्तरं किञ्चित् दिनानन्तरं सुखमपि आगमिष्यन्ति। दुःखम् आगमिष्यति चेत् उद्विग्नता न धारणीया। सुखम् आगमिष्यति चेत् स्पृहा न त्याज्या। एवं स्थितधिर अर्थात सुखम आगमिष्यति चेत् भवतु नाम, दुःखम् आगमिष्यति चेत् भवतु नाम, उद्विग्नता न धारणीया। आत्महत्यादिकं न कर्तव्यम्। अस्माभिः कुत्रचित् श्रुतमस्ति, अहो तेषां गृहे बहु कष्टमस्ति, बहु दुःखमस्ति, पुत्रपरिवाराणां बहु कष्टमस्ति, रोगादीनां बहु कष्टमस्ति, अत एव तेन रज्जुं तत्र स्थापयित्वा गले स्थापयित्वा आत्महत्या कृता। अत एव तत्र समाधानं प्रदत्तमस्ति, स्थितधिर्मुनिरुच्यते। स्थितधिर्मानवाः भवन्तु, उद्विग्नाः मानवाः मा भवन्तु। अनेन प्रकारेण स्थिरबुद्धियुक्ताः मानवाः भवन्तु, निस्पृहाः भवन्तु, विगतस्पृहाः भवन्तु। एवं भयक्रोधादीनां येषां मनसि नाशो भवति तादृशैर्भाव्यं। न भयादिकं धारणीयं, न क्रोधादिकम् अपि धारणीयम्। एवं स्थितधिर्भूत्वा स्वगृहे स्थेयम्, आत्महत्या न करणीया। रज्जुगले बद्ध्वा प्राणत्यागो न विधेयः इति गीतायां स्पष्टम् उक्तमस्ति। अधुना नैतिकमूल्यानां पतनम् अस्माभिः विलोक्यते। नैतिकमूल्यानां विलोकनं जायते इति अस्माभिः विलोक्यते। यथा भ्रष्टाचारः अस्माभिः विलोक्यते, लोलुपता, धनस्य लालसा अस्माभिः विलोक्यते। तेन कारणेन मानवानां पतनं भवति। अत एव गीतायां पतनं मास्तु एतदर्थम् उक्तमस्ति, उद्धरेत् आत्मात्मानम् आत्मानम् अवसादयेत्। आत्मैव आत्मनो बन्धु, आत्मैव रिपुरात्मनः। आत्मनः सदा सर्वदा उद्धारो कर्तव्यः, आत्मानः अवसादनं। भ्रष्टाचारादिकं कृत्वा, लोलुपतां धारयित्वा अस्माभिः अधुना विलोक्यते। समस्या अस्ति यत् खाद्यपदार्थे मिश्रणं बहु भवति। खाद्यपदार्थे मिश्रणं भवति, एतदर्थं जनाः रोगग्रस्ताः भवन्ति, मरणासन्नाः भवन्ति।
कुत्रचित् शुद्धं सात्विकं न अन्नं प्राप्यते न दुग्धं प्राप्यते न घृतं प्राप्यते इति अस्माभिः बहु श्रूयते। शुद्धं किमपि नास्ति। दुग्धेपि कृत्रिमं दुग्धं स्थापयित्वा सर्वत्रैव वितरणं भवति। घृतेपि कृत्रिमं घृतं मिश्रणं कृत्वा बहुमूल्यं गृहीत्वा ते वितरणं कुर्वन्ति। तद्वत् सर्वत्रैव खाद्यपदार्थेषु सर्वत्रैव मिश्रणं भवति। कृत्रिमता तत्र वर्तते। अत एव किमर्थमिति चेत् तर्हि भ्रष्टाचारः, धनलोलुपता। एतदर्थमेव भगवता श्रीकृष्णेन उक्तमस्ति यत् सामाजिकमूल्यानां पतनं मास्तु। एतदर्थम् उक्तमस्ति उद्धरेत् आत्मानम् अवसादयेत्। आत्मैव आत्मनो बन्धु आत्मैव रिपुरात्मनः। आत्मनः अवसादनं केनापि मानवेन न करणीयम्। यदि क्रियते चेत् तदा तु ते नरकं प्रति ते गमिष्यन्ति इति स्पष्टं गीतायाम् उक्तमस्ति। त्रिविधं नरकस्य द्वारं लोलुपता अपि नरकस्य द्वारं प्रतिपादितमस्ति। अत एव भवतां लोलुपतां, भवतां भ्रष्टाचारादिकं सम्मिश्रणादिकं खाद्यपदार्थेषु इति सामाजिकपतनं यदि भवतां भविष्यति चेत् तदा अन्येषां जीवनं नष्टं भविष्यति। अन्येषां हत्याकरणस्य पापं भवतां मस्तके आगमिष्यति। एतदर्थं भगवता श्रीकृष्णेन उक्तमस्ति नरकं प्रति वासो भविष्यति ये भ्रष्टाचारिणः सन्ति तेषाम्। अत एव उक्तमस्ति आत्मानम् अवसादयेत्, आत्मनः उद्धारो कर्तव्यः, समीचीनरीत्या व्यापारो कर्तव्यः, शुद्धं सात्विकं मूल्यादिकं सर्वं समीचीनरीत्या गृहीत्वा स्वकीयकार्यं कर्तव्यम् इति तु समस्यायाः समाधानमपि प्रदत्तम् अस्ति। सामाजिकमूल्यानां पतनम् इति समस्या वर्तते, तस्य समाधानमपि गीतायां प्रदत्तम् अस्ति। अधुना व्यसनमुक्त्यर्थं समाजे अस्माभिः विलोक्यते बहु व्यसनं प्रचलति। कारणं प्रतिदिनं वर्तमानपत्रे अस्माभिः पठ्यते यत् ड्रग् बहु प्राप्तं भवति। गाञ्जादिकम् एवं भिन्नभिन्नप्रकारकं मादकद्रव्यं ड्रग्स् इति उच्यते भाषायाम्। अत एव तत्सर्वं गृहीत्वा ये युवानः सन्ति ते तु मृतप्रायाः एव भवन्ति। कारणं बहु विषयुक्तं शरीरे पदार्थं मादकपदार्थं गच्छति। अत एव मनः अपि विक्षुब्धं भवति, व्यग्रता शरीरे आगच्छति। एवं किं कर्तव्यम्, इदं कार्यं कर्तव्यं वा इदं कार्यं न कर्तव्यम् इति ज्ञानं न भवति। अत एव तादृश व्यसनमुक्त्यर्थमपि भगवता श्रीकृष्णेन
उक्तमस्ति यत् कदापि मानवेन व्यसनं न कर्तव्यं। बहु बहु अत्र अधुना समाजे दूषणं समस्या वर्तते व्यसनस्य। अत एव व्यसनस्य ग्रहणं नैव कर्तव्यं। बहु बहु अस्माभिः पठ्यते, बहु बहु प्राप्तं भवति। एवं भिन्न भिन्न प्रकारेण प्राप्तं भवति, रसरूपेण, घनपदार्थरूपेण, रसायनरूपेण। अत एव उक्तमस्ति भगवता श्रीकृष्णेन गीतायां तस्य समाधानं प्रदत्तम् अस्ति। यतो यतो निश्चरति मनश्चञ्चलम् अस्थिरं ततस्ततो नियम्येतत् तात्मन्येव वशं नयेत्। मनस्तु अतीव चञ्चलं भवति, कारणं व्यसनं क्रियते, अत एव मानसिकचञ्चलता बहु आयाति। अनेन प्रकारेण विभिन्न तत्र कामक्रोधादि मोहादि बहवः विकाराः समुत्पन्नाः भवन्ति। अत एव भगवता श्रीकृष्णेन उक्तमस्ति नियम्येतत् तदात्मन्येव वशं नयेत्। पुनः पुनः चञ्चलं मनम् अवरुद्ध्य सन्निरुद्ध्य हठात् बलात् भगवतः परमात्मनि निरुद्धं कर्तव्यम्। परमात्मनि एव मनः संस्थापनीयम्। कारणं चञ्चलं वर्तते। चञ्चलं मनम् अस्ति, उपरि मादकपदार्थस्य सेवनं कृतम्, अत एव बहु चञ्चलं जातम्। अत एव मन आधस्व मयि बुद्धिं निवेशय इति उक्तमस्ति। मनः भगवता श्रीकृष्णस्य चरणकमलेव प्रस्थापितव्यं। बुद्धिर्भवति न, तत्र गन्तव्यं, तत्र किञ्चित् प्राप्तं भविष्यति। मदिरापानं तत्र भवति, अस्माभिः तत्र गत्वा मदिरापानं क्रियते इति बुद्धिरस्ति। बुद्धि एवं मनः मयि आधस्व इति भगवता श्रीकृष्णेन तस्य समाधानं प्रदत्तमस्ति। चञ्चलं मनं मम चरणकमले स्थापनीयं, बुद्धिरपि मम चरणकमले स्थापनीया। अत एव अवश्यमेव युवा धनस्य रक्षा भविष्यति। स्वयमेव मनः स्थिरं भविष्यति। व्यसनमुक्ति ते युवानः व्यसनमुक्ताः ते भविष्यन्ति। अनेन प्रकारेण अधुना भयम् एवं अहङ्कारविषये अपि समस्या वर्तते। एका समस्या वर्तते, सर्वत्रैव भयम् अस्ति, एवं अहङ्कार इति समस्या अधुना प्रचलति सर्वत्रैव। तदर्थम् उक्तमस्ति भगवता श्रीकृष्णेन न भेतव्यम्, अहङ्कारादिकमपि किमपि न करणीयम्। यदा भयप्राप्तिर्भविष्यति चेत् तदा किं कर्तव्यम्? अन्ते च भगवता श्रीकृष्णेन उक्तमस्ति मानवैः कदापि स्वजीवने भय न स्थापनीयं। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो
मोक्षयिष्यामि मा शुचः। अन्ते च भगवता उक्तमस्ति सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। भयप्राप्तिर्भविष्यति चेत् संसारभयो वा अन्यत् किमपि भयादिकं किमपि प्राप्तं भविष्यति चेत् अहङ्कारादिकं किमपि आगमिष्यति चेत् तदा तु सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। सर्वं त्यक्त्वा लौकिकधर्मं वैदिकधर्मं सर्वधर्मादिकं त्यक्त्वा मामेक शरणं व्रज। एकैक मम एव शरणं त्वं व्रज आगच्छ। यदि त्वया मम शरणे आगमनं कृतमस्ति चेत् तदा तु सर्वपापानां मुक्तिर् अहमेव कारयिष्यामि इति तु भगवता स्पष्टं निवेदितमस्ति। अत एव या समस्या मया अत्र प्रतिपादिता सा सर्वा समस्या मानवजीवने अधुना अस्माभिः विलोक्यते। केवलं अत्र तु पञ्च वा षष्ठ समस्या एव मया प्रतिपादिता, किन्तु नैका समस्याः जीवने वर्तन्ते। तासां सर्वासां समस्यानां समाधानं गीतायां भगवता श्रीकृष्णेन प्रदत्तम् अस्ति। अत एव श्रीमद्भगवद्गीता अस्माकं धर्मग्रन्थः, हिन्दुजनानां धर्मग्रन्थो विद्यते। अस्यैव ग्रन्थस्य जयन्ती अस्माभिः महोत्सवरूपेण आचर्यते। अन्येषां ग्रन्थानां कुत्रापि जयन्ती महोत्सवः न भवति, किन्तु गीता जयन्ती महोत्सवः सानन्देन सर्वेपि जनाः कुर्वन्ति। उत्साहेन कार्यक्रमादिकं सर्वं कुर्वन्ति। प्रसारादिकं सर्वे ते कुर्वन्ति। कारणं किं? कारणम् अस्याः गीतायाः उपरि सम्पूर्णविश्वे बहु टीका यदि प्राप्यते चेत् तदा अस्याः श्रीमद्भगवद्गीतायाः उपरि एव अस्माभिः प्राप्यते। महानुभावैः, लेखकैः, चिन्तकैः बहु मनोमन्थनं यदि कृतमस्ति चेत् तदा तु श्रीमद्भगवद्गीतायामेव कृतम् अस्ति। एतदर्थम् अद्य गीताजयन्ती महोत्सवः विद्यते। मया किञ्चित् मानवजीवने समस्यायाः समाधानं केन प्रकारेण कुत्र अस्ति इति दिङ्मात्रम् अत्र अस्मिन् व्याख्याने मया प्रतिपादितमस्ति। यदा विशेषरूपेण अस्याः गीतायाः परिशीलनं क्रियते, आलोडनं क्रियते, तदा तु विशेषरूपेण प्रत्येकस्मिन् श्लोके समाधानम् अस्माभिः प्राप्यते, मानवजीवनस्य समाधानम् अस्माभिः लभ्यते एव इति उक्त्वा मया विरम्यते। जयतु संस्कृतं, वदतु संस्कृतं, जयतु भारतं, जयतु संस्कृतं। नमो नमः।